अथ श्रीनारसिंहनखरस्तुतिः। नारसिंहनखा विश्वमुखा विश्वगुणोत्तमाः पान्तु मां परितो नादिदुःखसंसारदारणाः। नारसिंहनखाश्चक्षुःशक्तयो विश्वदर्शनाः पापानन्त्यहतं दृष्ट्वा रक्षन्तु विविधाद्भयात्। नारसिंहनखा विश्वश्रवणाः श्रोत्रशक्तयः श्रुत्वा ज्ञानमनाद्यन्तं कृत्वा पान्तु विबन्धनात्। नारसिंहनखा विश्वभक्षणा मुखशक्तयः भुक्त्वा स्वाख्यं रसं नित्यं पालयन्तु गुणोत्कराः। नारसिंहनखा विश्वाघ्राणनाघ्राणशक्तयः।